శ్రీ గురుభ్యో నమః. శ్రీ బాలా త్రిపుర సుందరీ రక్షాస్తోత్రము. సర్వలోకైకజననీ సర్వాభీష్టఫలప్రదే రక్ష మాం క్షుద్రజాలేభ్యః పాతకేభ్యశ్చ సర్వదా. జగద్ధితే జగన్నేత్రీ జగన్మాతర్జగన్మయే జగద్దురితజాలేభ్యో రక్ష మామహితం హర. వాङ्मनः कायकरणैर्जन्मान्तरशतार्जितं पापं नाशय देवेशी पाहि मां कृपयानिशम्. जन्मान्तरसहस्रेषु यत्कृतं दुष्कृतं मया तन्निवारय मां पाहि शरण्ये भक्तवत्सले. मया कृतान्यशेषाणि मदीयैश्च कृतानि च पापानि नाशयस्वाध्य पाहि मां परदेवते. ज्ञानाज्ञानकृतैः पापैः सम्प्राप्तं दुरितं क्षणात् निवारय जगन्मातरखिलैरनिवारितम्. असत्कार्यनिवृत्तिं च सत्कार्यस्य प्रवर्तनं देवतात्मानुसन्धानं देहि मे परमेश्वरी. सर्वावरणविद्यानां सन्धानेनानुचिन्तनं देशिकाङ्घ्रिस्मृतिं चैव देहि मे जगदीश्वरी. अनुस्यूतपरब्रह्मानन्दामृतनिषेवणम् अत्यन्तनिश्चलं चित्तं देहि मे परमेश्वरी. सदाशिवाद्यैर्धात्र्यन्तैः देवताभिर्मुनीश्वरैः उपासितं पदं यत्तद्देहि मे परमेश्वरी. इन्द्रादिभिरशेषैश्च देवैरसुरराक्षसैः कृतं विघ्नं निवार्यासु कृपया रक्ष माम्. आत्मानमात्मनः स्निग्धमाश्रितं परिचारकं द्रव्यदं बन्धुवर्गं च देवेशि परिरक्षणः. उपासकस्य यो मे यथाशक्त्यनुकूलकृत् सुहृदं रक्षतं नित्यं द्विषं तमनुकूलय. दैहिकान्नानाहेतुकात् केवलाद्भयात् पाहि मां प्रणतापत्तिभञ्जने विश्वलोचने. नित्यानन्दमयं सौख्यं निर्मलं निरूपाधिकं देहि मे निश्चलां भक्तिं निखिलाभीष्टसिद्धिदे. यन्मया सकलोपायैः करणीयमितः परं तत्सर्वं बोधयस्वाम्ब सर्वलोकहिते रते. प्रदेहि बर्धियोगं तं येन त्वामुपयाम्यहं कामानां हृदयसंरोहं देहि मे कृपयेश्वरी. भवाब्दौ पतितं भीतमनाथं दीनमानसम् उद्धृत्य कृपया देवि निधेहि चरणाम्बुजे. इति श्री बाला रक्षास्तोत्रं सम्पूर्णं शुभम्.